हे बघ असा मोबाईल धरायचा इथंच फक्त जसं धरला तसा इकडून सुरुवात आता हे बघ असं इकडून असं सुरुवात इकडून असं समोरून हा सगळ्याचे चेहरे आले दिसतंय तुला द्रोणा सदस्तमासादता वरिवोधातामोभौ भवमुष्टवृत्रहन्तामः परिशीराभो बधूनाम् अभ्यर्षमहानाम् देवानाम् दीतिमन्धास अभिवाजामुतस्रवाः त्वमश्चाचरामतीतयसं दिवे देवे इन्दोत्सेन आशताः पुनातीते परिश्रुतं सोमं सूर्यस्य दुहिता वारे एन शश्वतासनाः समन्दी समर्य आगृणाति योषानो दश तथा आरप्पार्ये दिवि तमीहिन्वन्तमग्रिवोधमन्तबाकुरं द्रुतं त्रिधातु वारुणं मदो अभिनमस्याहुतश्चावन्ति धेनवाः पितुं समनिन्द्राजपाताभे नमः स्वाहा ओम हरि मरकटाय अस्य इन्द्रो मदेश्वा विश्वावृत्राणि विघ्नते शिरो मघाचामं हते पवस्वते भवीरति पवित्रं सोमरक्षम् इन्दुमिन्द्रावृषावीशा आवाचस्वमहे अप्सो वृषेन्दोद्धुं नवत्तामः आयोनिं धरणसित्सादः अधक्षितप्रियं मधुधारा आसुवस्य देवताः आपो आपो वसुकृतोः महान्तं स्वामहेरन् आपो अर्षन्ति सिन्धवः यत्कोभिरवासयुज्यते समुद्रो अप्समामृगे विश्वं गोधर्मो दिवः सोमः पवित्रे अस्मयुः आचक्रस्वासा हरिर्महामित्रो न दर्शतः संसूर्येण रोचते गिरिश्च इन्द्र पूजासा पृच्छन्ते अपस्युवाः याभिर्मदा आयुषुम्भसे त्वन्त्वामदा आयुविष्णवे ऊक्लो कृत्स्नमीमहे तव प्रशस्तयो मही अस्मभ्यामिन्दविन्द्रियो मध्वपवस्वधाराय परजन्यो अवृष्टिमाम् इव घोषा इन्दो दशा अष्टश्वशावा अजसावुता आत्मा यज्ञस्य पूर्व्यः एष देवो मर्त्योपर्णवीरेव दीयते अभिद्रोणान्यासदम् एष देवो विपाकृतो परांसि धावते पवामानो अदा आभ्या एष देवो विपन्यभिः पवामान ऋतायुभिः हरिर्वाजा आयमृज्यते।